तथक् किं तथक् किं तथक् किम् स्वदेशेषु धन्यः समाचारतेषु मतो न चान्यः नश्चेन्न लग्नं गुरोरं ध्रिपद्मे तथक् किं तथक् किं ले भूपभूपालवृन्दैः भुपा सेविनं यस्य पाकारलिङ्गं ने न लग्नं गुरोरङ्गिपद्मे तत इं तत इं ततसिं ततस्विम्

मम सपोर्टोस्तुया सपरिवारस्य वरे शंकरये वरे स्थित समस्त शिष्य शिष्या भक्तजनानां च क्षेमस्य पीरे विजय शुभायै आयश्यान्दाः आयुः आरोग्यं ऐश्वर्यं वृद्धं धर्मं अर्थं कामं मोक्ष चतुर्विधपुरुषार्थपूर्णं वः प्राप्तं सन्वां आध्यात्मिका आदिदैविकानि आदिभौतिकानि त्रिधानां पत्रये नमः सम्मत ॐ येन्द्रक्ष दिव्यमहाप्राद

मन्दालसं चमकरालय कन्यकायाय केशु संस्थितायै तस्यै नमस्त्य भुवनैकगुरुस्तरण्यैतानि मादृशो मनुरीव ममोद्वलेया सा मे श्रियं दिशतु सागरसम्भवाया आमीलिताक्षं मरिगम्यं मुदा मुकुन्दम् निमेष नमोऽस्तु रमणीयगुणाणवायै शक्यै नमोऽस्तु शतपत्र निकेतनायै पुष्यै नमोऽस्तु पुरुषोत्तम वल्लभा

yeah ശതവക്തമണ്ഡലാ ദർപ്പം ചാർജ്ജലം പദമെന് മു कृष्ण कुडु नगे राम कष्ट सहसु सने इन्नष्टु रामाय कष्ट सहसु सनेष्टु राम इन्नष्ट हृदय ते राम केसी कदम त तिरते कोडु राम निन्ने गळ yeah yeah नमो नम स्पादुकाभ्यां नमो